देवानां पदवी देवानां कवीनां पदवी देवानां पदवी कवीनां पदवी कवीनां पदवी कवीनां कवीनां पदवी कवीनां पदवीति पदाभिः कवीनां कवीनां विप्राणां कवीनां विप्राणां महिषो विप्राणां महिषः विप्राणां महिषो विप्राणां महिषो मृगाणां महिषो विप्राणां महिषो मृगाणां महिषो मृगाणामिति मृगाणां श्येनो वृद्धानां श्येनो वृद्धानां वृद्धानां स्वधीभिः वृद्धानां वृद्धानां स्वधीतर्पणानां स्वधीतर्पणानां सोमोवनानां स्वधीतर्पणानां सोमाः स्वधीतर्विश्वाभिः वनानां सोमोवनानां सोमः पवित्रं सोमोवनानां सोमः पवित्रं सोमः पवित्रमत्यते पवित्रं सोमः पवित्रमत्यते पवित्रं पवित्रमत्येत्यते पवित्रं पवित्रमत्येति भन्